आरभताम्। नमो नमः सर्वेभ्यः। अद्य प्रियसूक्तिसुधायां पुस्तकं वर्तते भाति मे भारतमिति। तत् पुस्तकम् अधिकृत्य अस्माभिः चर्चा करिष्यते। तत्र इदं पुस्तकं रमाकान्तशुक्लमहोदयैः लिखितं वर्तते अथवा तैः रचितं वर्तते। अत्र किं वैशिष्ट्यम् इत्युक्ते यदि कश्चित् संस्कृतज्ञः भारतस्य सम्पूर्णां महिमां जिज्ञासते चेत् इदं पुस्तकं पठित्वा अष्टोत्तरशतसङ्ख्यकैः श्लोकैः पद्यैः एव भारतस्य महिमां निश्शेषतया ज्ञातुं प्रभवति। पुनश्च पुस्तकस्था भाषा अपि अतीव सरला वर्तते। नाम काव्यसौष्ठवमपि अस्मिन् पुस्तके वर्तते। पुनश्च सरलया भाषया एव भारतस्य महिमां कश्चिदपि संस्कृतज्ञः ज्ञातुं शक्नोति। तर्हि अस्मिन् पुस्तके वयमद्य चर्चां कुर्मः। प्रथममहम् आमन्त्रयामि पूर्णानन्दमहोदयं प्रियपङ्क्तेः उपरि चर्चां करोतु इति। नमस्कारः। श्रीहरि श्री वल्लभाचार्य चरणाविजयन्ते श्री बालकृष्णः प्रभुर्विजयते। नमस्सर्वेभ्यः विद्वद्भ्यः। फेसबुक माध्यमेन च येऽपि शृणुयुः तानपि सर्वान् विनोद वन्दे। अहं पूर्णानन्द नाम। कञ्चित् परिचयं ददामि मम। अहमिदानीं सम्पूर्णानन्द संस्कृतविद्यालये तस्य मुम्बापुरीस्थशाखायाम् इदानीं शाङ्करवेदान्तम् अधिकृत्य शास्त्रीपरीक्षार्थम् अधीये। सम्प्रदायेन अहं वल्लभो वैष्णवः, तथापि शाङ्करवेदान्ते अपि मम रुचिर्वर्तते। अतः प्राक् तु मया न्यायादिकम् अधीतमस्ति, सिद्धान्तकौमुदीमपि कृतवान् अस्मि। अस्मिन् प्रकृतकाव्ये तु मम प्रिया पंक्तिः भूतले भाति मे नारतं भारतम् इत्येव वर्तते। इयं पंक्तिः तु प्रतिपद्यं पुनरावर्तते। सम्पूर्णे काव्ये प्रतिपद्यं इयं पंक्तिः पुनरावर्तते। अपि च इयं पंक्तिः शीर्षकत्वेनापि नियोजिता। भाति मे भारतम् इति लाघवार्थं लिखितमस्ति। वस्तुतस्तु कविवरैः इयमेव पंक्तिः सुनियोजिता आसीत्। अतः मम शैली कीदृशा वर्तते इति अहं निरूपयामि। प्रथमं तु अहम् एकं पदम् अधिकृत्य तस्य व्युत्पत्तिं वदामि, अनन्तरं काव्यसङ्गतिमपि च वदामि। अतः प्रारभे। भारतम् इत्यत्र पदद्वयं वर्तते। भारतम्। भा नाम विद्या, दीप्तिः, ज्योतिः, द्युतिः इति सर्वे जानन्ति। रतं नाम भासु रतं नाम 14 विद्यासु रतम् अथवा 64 कलासु रतं यद् वर्षं तद् भारतम्, अथवा भासु रतिर्यस्य तद् भारतम् इति समासो अपि सम्भवति। अत्र काव्ये संगतिः कुतः भवति? लोकगीतेषु चित्तं यदि यं रतं, लोकनृत्येषु चित्तं यदि यं रतं, लोककृत्येषु चित्तं यदि यं रतं, भूतले भाति तन्मामकं भारतम्। भूतले भाति मे नारतं भारतम् इति काव्यसङ्गतिरपि दृश्यते। अतः इयं व्युत्पत्तिः साधिता वर्तते। अपरा च व्युत्पत्तिः सम्भवति लीलात्मिका। एका विशेषता अस्य काव्यस्य वर्तते यदत्र लीलामाहात्म्यम् अस्ति। भागवतमाहात्म्यमपि अत्र विद्यते। एकेन पद्येन कविवरैः भागवतमाहात्म्यमपि सूचितम्। अनेन ज्ञायते कविवराः वेद वेदान्त भागवतादि रसज्ञाः भवन्ति इति कविवराणां काव्यस्यापि विशेषता वर्तते। अतः भः नाम भगवान् पुरुषोत्तमः। भः भगवती
आरतिः आरतिर्नाम कार्त्स्न्येन आङ् अभिविधौ अभिधिर्नाम कार्त्स्न्यं पूर्णतया रतिः आरतिः। तो भगवती पुरुषोत्तमे आरतिः यस्य तत् भारतम् अथवा यस्मात् भारतादेव सर्वे भगवन्तं पुरुषोत्तमं ज्ञातुं प्रभवन्ति, अतः यस्मात् इति भारतम्। तद् लीलामाहात्म्यं तु अग्रे अहं वक्ष्ये श्लोकेन सङ्गतिम्। अत्र भाति इति पदं पश्यामः। भाति इत्यस्य बहवो अर्थाः सम्भवन्ति। हिंदी भाषायां तु श्रूयते मुझे बहुत भाता है, सोऽपि अर्थः अत्र सम्भवति। भाति नाम रोचते, भा दीप्तौ रुच दीप्तावभिप्रीतौ च, रुच धातुरपि दीप्तौ वर्तते। तो मम भारतं मे रोचते इत्यपि अर्थः व्यञ्जनया सम्भवति। अत्र भाति इत्यस्य नाम प्रकाशते द्योतते इत्यर्थः अभिधया वर्तते। अत्र वैविध्येन वैचित्र्येण नाना प्रकारेण कविवरैः भारतं कीदृशं भाति, कीदृशं प्रतीयते, कीदृशं ज्ञायते अथवा कीदृशं द्योतते तद् वर्णितमस्ति काव्ये। सर्वत्र दरीदृश्यते। भाति इत्यस्य अपरोऽपि अर्थः भवति प्रकाशयति। यतोहि भारतं विश्वगुरुत्वेन जगत् प्रकाशयति इत्यपि अर्थः अन्तर्भावित अन्यर्थत्वेन भा धातोः सम्भवति। अन्तर्भावित अन्यर्थो नाम निजन्त प्रयोगो भवति प्रकाशयति, प्रकाशते सामान्य प्रयोगः, प्रकाशयति निजन्त प्रयोगः। तो भारतं जगत् प्रकाशयति इति समर्पण श्लोके एव दृश्यते। भारतात् भाति मे भूतलं भूतलं, मम भूतलं भारतादेव भूतल रूपेण भूतलत्वेन भाति। यदि भारतं न स्यात् तर्हि भूतलं भूतलं न स्यात्। अतः भारतं विश्वगुरुत्वेन यथा सूर्यः सम्पूर्णं लोकत्रयं प्रकाशयति तथैव भारतमपि जगतीतलं प्रकाशयति इत्यर्थः भवति। भातिर्नाम द्युतिः क्तिन् प्रत्ययान्तम्। एकस्तु अर्थः भाति नाम तिङन्तम्। एको अर्थः भवति भाति इत्यस्य क्तिन् प्रत्ययान्तम्, यथा द्युतिः प्रकाशः प्रभा, द्योतनं द्युतिः भावे क्तिन् कर्मणि वा। तत्र द्युतिर्नाम दिव्यता, तथा भारतस्य देवत्वमपि भवति। भातिर्नाम ज्ञानमपि, भारतस्य ज्ञानस्वरूपत्वमपि वर्तते। तो भाति भारतयोः किञ्चित् तादात्म्यं सूचितं वर्तते। एकः प्रश्नः सम्भवेत् यत् भातिः इत्यत्र विसर्गः क्व गतः। तत्र लुप्तविभक्तिकं पदं कल्प्यतां। लुप्तविभक्तिकं पदमपि बहुत्र दृश्यते एव। तो भाति इत्यस्य ज्ञानमप्यर्थो भवति। अनेन भारतस्य त्रिविधस्वरूपं दर्शितम्। एकं तु आदिभौतिकं स्वरूपं, भूतलरूपं, भूतले भाति नारतं भारतं। भूमिरूपं, भूमिखण्डरूपं यद् भारतं वर्तते पुण्यभूमित्वेन, कर्मभूमित्वेन, धर्मभूमित्वेन, तद् आदिभौतिकं स्वरूपं। यथा सरस्वती देव्याः त्रिविधस्वरूपाः दृश्यन्ते। एकं तु वाग्रूपा सरस्वती देवी, एका तु विद्यारूपा आध्यात्मिक स्वरूपं सरस्वती देव्याः, एकं तु आदिदैविकं स्वरूपं यत्र वयं चित्रे पश्यामः वीणां धारयन्ती एवं सा देवी। तदैव भारतमपि सरस्वती देव्या एव रूपान्तरं विद्यते इति मम मतिः। तदैव भारतस्य यद् आदिभौतिकं स्वरूपं तद् भूमिरूपं, पुण्यभूमिरूपं, पुण्यक्षेत्रं च भारतं, हिमालयाद् आसमुद्रं पुण्यक्षेत्रं च भारतम् इति पुराणेषु गीयते। आध्यात्मिकं स्वरूपं तु भाति भारतयोः तादात्म्येन सूच्यते। यथा आत्मा चैतन्यरूपं ज्ञानस्वरूपं तदैव भारतमपि ज्ञानस्वरूपं प्रभास्वरूपं। यथा सूर्यज्योतिः तयोः तादात्म्यं विद्यते तथैव भाति भारतयोः तादात्म्यम् ऐक्यं विद्यते। तादात्म्यं नाम ऐक्यं। तर्हि तदपि श्लोकेन अहं वदिष्यामि। तृतीयं स्वरूपं तु आदिदैविकं देवीरूपं। भारतमाता वयं पश्यामः चित्रेषु, भारतमाता एका वर्तते देवीरूपेण, सा आदिदैविकस्वरूपम्। अत्र
शम्प्रदं शङ्करं माधवं राघवम् इति श्लोकेन दशलीलायुतत्वम् उक्तं। दशलीलायुत देवत्वं नाम दशलीलायुतत्वम्। भागवते श्रूयते देवत्वं नाम दशलीलायुतत्वं। कृष्णस्य दशविधलीला भगवतः दशविधलीला भारते भागवतपुराणे दृश्यते। तदेव अत्र दशविधलीलायुतत्वम् अनेन श्लोकेन सूच्यते। यथा शङ्करः काश्यां कृष्णः वृन्दावने इत्यनेन सूचितम्। अग्रे गमिष्यामि। अनारतं भारतं भूतले भाति में अनारतं भारतम् इति सामान्यः पदच्छेदः सर्वविज्ञातः। अनारतं नाम अनवरतं, यस्याः प्रगतिः कदापि नावरुध्यते तद् अनारतं भारतम्। अपरञ्च नारतं भारतम् इत्यपि सम्भवति। नारं नाम नरसमूहः, नारं नरसमूहो नारं, नारं तनोति इति नारतम्। भूतले भाति मे मम नारदं भारतं नाम नरसमूहं यत् तनोति वर्धयति विस्तारयति तत् नारदं भारतं। कथं विस्तारयति? चतुर्विध पुरुषार्थ साधकत्वात्। अत्र अनेन सूच्यते प्राणिसङ्घं च प्रीणाति यद् दर्शनं भूतले भाति तन्मामकं भारतं। प्राणिसङ्घं नाम नरसमूहो नारं, नारं प्रीणाति यद् दर्शनं, यस्य दर्शनं नारं प्रीणाति तत् भूतले भाति मे नारदं भारतम्। कुतः प्रीणाति? सर्वार्थ साधकत्वात्। अनेन श्लोकेन सूच्यते अर्थकामान्वितं धर्ममोक्षान्वितं चतुर्विध पुरुषार्थः आगताः। भक्तिभावान्वितं ज्ञानकर्मान्वितं नैकमार्गैः प्रभुं चैकमाराधयत् भूतले भाति मे नारदं भारतम्। अनारतं वा भवतु नारदं वा भवतु, मुक्तिः कुत्र मुच्येत बद्धश्च मामन्तरा इत्यनेन सूच्यते। इदानीम् आदिदैविकस्वरूपं वर्णयामि लीलारूपेण, लीलारूपत्वेन। कृष्ण भक्ति प्रदत्वेन, पुरुषोत्तम भक्ति प्रदत्वेन भारतस्य सर्वोद्धारकत्वम् अपि उक्तं भवति। इदं पद्यं तु मम सर्वप्रियं वर्तते। यत्र वृन्दावने गोधनं चारयन् स्वीय मन्दस्मितैः पापमुन्मूलयन्, सध्यानं सध्यानं शृण्वन्तु सर्वे। यत्र वृन्दावने गोधनं चारयन् इति क्षत्री प्रत्ययान्तं कृत्वा वर्तमानकालिकत्वं सूच्यते। कृष्णः एकदा आगतवान्, भूतले वृन्दावने आगतवान्, लीलां कृतवान्, गोधनचारणं कृतवान् इत्येवं भूतकालं नास्ति, वर्तमानकालिकत्वम् अस्ति। वृन्दावने गोधनं चारयन्, इदानीं चारयति, कृष्णः अस्ति तत्र, विद्यते। एवं स्वीय मन्दस्मितैः पापम् उन्मूलयन्, एवं पापम् उन्मूलयति। अतः भारतस्यापि सर्वोद्धारकत्वं वर्तते। अद्य कृष्णः तत्र वर्तते, विद्यते भगवान्। एवं नास्ति यदि एकदा आगतवान्, नास्ति तथा। अनेन कविवराणां वेद वेदान्त रसज्ञत्वमपि ज्ञातं भवति। चारु कादम्बिनी नीलगोपालको भूतले भाति मे नारदं भारतम्। सर्वोद्धारकत्वम् अग्रिम 46 श्लोके वर्तते। यत्र हूणा स्तुरुष्का शका बर्बरा म्लेच्छका यावना एत्य यातालयम्। सर्वे अपि आर्याश्च अनार्याश्च अत्र आगत्य लयं यातः। कुतः? यत् परब्रह्मलीलास्थली विद्यते, परब्रह्मलीलास्थली विद्यते भारतम्। भूतले भाति मे नारदं भारतम्। इदं भागवतेनापि संगच्छते। एनं विदन्त्यतितरन्ति। भागवते उच्यते हूणाः स्तुरुष्काः यवनाः सर्वे लयं गताः कृष्णं पुरुषोत्तमं ज्ञात्वा। उक्तं च भागवते। कुतः? एवं स्वरूपं भागवतस्य कुतः वर्णयामि? देवा अपि यत्र आगन्तुं तेषां इच्छा वर्तते, देवानामपि। ते वदन्ति देवाः, अहो अमीषां किमकारि शोभनं प्रसन्न एषां स्विदुतः स्वयं हरिः। येषां हरिः स्वयं प्रसन्नः तस्य भारतस्य का महिमा स्यात्? कः महिमा स्यात्? प्रसन्न एषां स्विदुतः स्वयं हरिः यैर्जन्म लब्धं नृषु भारताजिरे। नृषु यैः भारते जन्म लब्धं मुकुंद सेवोपैकं स्पृहाहिनः। देवानामपि मुकुंद सेवायाः स्पृहा वर्तते। तदुक्तं 99तमे श्लोके। स्वीय भक्त्या तथा तोषयन्ति प्रभुं। स्वीय भक्त्या जनाः यस्मिन् क्षेत्रे प्रभुं तोषयन्ति तद् मम भारतं भाति।
धन्यवादः। पूर्णानंद महोदयाय धन्यवादाः। अग्रिमा वर्तते योगिता छत्रे महोदया। सा आगत्य स्वप्रियपङ्क्तिं व्याख्यातु इति प्रार्थये। सर्वेषां कृते एकापि प्रार्थना वर्तते यत् स्वीयं परिचयं स्वीयं संक्षिप्तं परिचयम् अत्र ददतु इति। नमस्कारः। सर्वेभ्यः नमस्काराः। मम नाम कुमारी योगिता छत्रे। अहं मूलतः गोवातः अस्मि। मम शिक्षणं तावत् शृङ्गेरी परिसरे राष्ट्रीयसंस्कृतसंस्थानस्य शृङ्गेरी परिसरे अभवत्। अहं व्याकरणशास्त्रम् अधीतवती अस्मि। साम्प्रतम् अमृताविश्वविद्यापीठं बेङ्गलूरु इत्यत्र कार्यरता वर्ते। सर्वादौ अहम् एतस्य उपक्रमस्य आयोजकान् हृदा अभिनन्दामि, यतोहि ईदृशाः अभिनवाः उपक्रमाः यदि क्रियेरन् तर्हि अस्माकं सर्वदा प्रवृत्तिः भविष्यति। यतोहि यदा अस्माकं शिक्षणकालः समाप्यते तदा एतादृशेषु उपक्रमेषु अस्माकं गतिः न भवति, अथवा बलेन अस्माभिः तत्र उपविष्टं भवति, किमपि पुस्तकम् उद्घाटनीयम्, अनन्तरम् एकाकिना उपविश्य तत् पठनीयं, तत्र उचितं न भवति। किन्तु एतादृशाः उपक्रमाः यदि आयोज्यन्ते तर्हि वयं सर्वेपि मिलित्वा किमपि चिन्तनं कुर्मः इति तत् बहु आनन्दास्पदं भवति। इत्यतः तेभ्यः अभिनन्दनानि तथा च धन्यवादान् अपि वक्तुम् इच्छामि। अत्र कानिचन मम मित्राणि वर्तते प्रयागराजतः। अन्येपि संस्कृतज्ञाः शास्त्रज्ञाः अत्र सन्ति। तेभ्यः पुनरपि नमस्कारम् उक्त्वा अग्रे प्रवर्ते। पद्मश्री पुरस्कारभाजः श्री रमाकान्तशुक्लवर्याः यथा विघ्नेश्वर्यः उक्तवान् तथा अत्यन्तं रम्यया सुललितया च भाषया स्रग्विणी वृत्तेन भारतस्य वर्णनपरं इदं महत् काव्यं विरचितवन्तः। तत्र सर्वेपि श्लोकाः यद्यपि रमणीयाः तथापि मम बहु अधिकम् इष्टं पद्यम् एतद् वर्तते। चञ्चलां राजलक्ष्मीमुलूकश्रितां सर्वशुक्लां च वाणीं मरालस्थितां यत्र लोको यथेष्टं मुदा वन्दते भूतले भाति तन्मामकं भारतम्। मया काचिदेका पङ्क्तिः न चिता अथवा शब्दोऽपि न चितः, पूर्णं पद्यमेव स्वीकृतं वर्तते। अस्य सामान्यः अर्थः एवं पद्यस्य: यत्र देशे स्वेच्छानुगुणं जनाः उलूकवाहनां चञ्चलां लक्ष्मीं भजन्ते अथवा हंसारूढां सर्वशुक्लां सरस्वतीं भजन्ते तत् मम भारतं भूतले सुशोभितं वर्तते इति। इदानीम् अस्य भावार्थं पश्यामः। अहं यद्यपि वैयाकरणी तथापि बहु व्याकरणविशेषान् अत्र वक्तुं नेच्छामि। केवलं किमर्थम् अस्य भावार्थः मह्यं रोचते तद् वक्तुमीहे। अस्माकं परम्परायाम् अथवा संस्कृतौ तावत् चतुर्णामपि पुरुषार्थानां समानं महत्त्वं वर्तते। धर्म अर्थ काम मोक्षाः सर्वेपि महत्त्वपूर्णाः एव। प्रायः केचन विद्वांसः अथवा वैदेशिकाः वेस्टर्न् स्कालर्स् चिन्तयेयुः यत् अस्माकं संस्कृतौ अर्थार्जनस्य अथवा कामपूरणस्य तावद् महत्त्वं नास्ति, तस्य अनुमोदनं नास्ति अस्माकं संस्कृतौ इति चिन्तयेयुः। परन्तु वास्तविकता तु तथा नास्ति इति वयं जानीमः। सर्वेषामपि पुरुषार्थाणां महत्त्वं वर्तते एव। मनुष्येण सर्वेणापि जीवने यथायोग्ये समये यथायोग्यं कार्यं करणीयं भवति। यदा विद्यार्जनं करणीयं तदा विद्यार्जनं, यदा धनार्जनं करणीयम् अर्थार्जनं करणीयं काम इच्छापूरणं च करणीयं तदा तत् सर्वं योग्ये काले करणीयं भवति इति अस्माकं संस्कृतिः वदति। एवञ्च अस्माकं सर्वेषामपि स्वस्य जीवने किं करणीयम् इति विषये चयनस्य अधिकारः वर्तते। कोऽपि निर्बन्धः अस्माकं संस्कृत्या कृतः नास्ति। नाम इदमेव करणीयं तथा न व्यवहर्तव्यम् इत्यादि केऽपि निर्बन्धाः अस्माकं संस्कृतिना कदापि न कृताः एव। अतः एव खलु बहूनि शास्त्राणि तथा च शास्त्राणां विविधाः शाखाः अपि उत्पन्नाः सन्ति। विविधाः वादाः अपि प्रवर्तन्ते। अपि च भगवता श्रीकृष्णेनापि भगवद्गीतायाम् उक्तं यथेच्छसि तथा कुरु इति। भवतः या इच्छा वर्तते तद् भवान् कर्तुम् इच्छति इति।
अयमेव भावः अस्मिन् पद्ये वर्तते इति मम भाति। ये जनाः सर्वशुक्लां सरस्वतीं सेवन्ते ते तत् कुर्वन्ति, ये जनाः लक्ष्म्याः सेवनं कर्तुम् इच्छन्ति ते तत् कुर्वन्ति। स्वेच्छानुगुणं यः लक्ष्म्याः सेवनं कर्तुम् इच्छति, अर्थार्जनं कर्तुम् इच्छति तत् सः करोति। यः सर्वदा सरस्वती सेवायां निरतः भवितुम् इच्छति सोऽपि तत् कर्तुं निर्बाधः अस्ति, तस्य कोऽपि निर्बन्धः तत्र नास्ति इति अस्य पद्यस्य भावार्थः इति मम भाति। अतः भारते जनाः यद्वा स्वेच्छया लक्ष्म्याः सेवनं कुर्वन्ति अथवा स्वेच्छयैव सरस्वती सेवरताः भवन्ति, तादृशः मम भारतदेशः समस्ते भूतले, न केवलं लघु प्रदेशे किन्तु समस्ते भूतले एव अत्यन्तं रमणीयः वर्तते, सुशोभते इति अत्र उल्लिखितमस्ति। इत्येतावदुक्त्वा एतम् अवसरं कल्पितवद्भ्यः कार्तज्ञं विनिवेद्य विरमामि। धन्यवादः। धन्यवादाः योगिता महोदयायै। अग्रिमः वर्तते देवाङ्गभट्टमहोदयः। सः आगत्य स्वीयां प्रियपङ्क्तिं व्याख्यातु इति प्रार्थये। नमो नमः। श्रूयते? आम् श्रूयते। नमो नमः। अहं भट्टदेवाङ्गः। विषयम् उपस्थापयामि। विविधतासु एकता, एतदेव अस्ति अस्माकं भारतस्य वैशिष्ट्यं। भारतदेशे वेशभूषाशनोपासना पद्धति क्रीडनामोदसंस्कारवृत्त्यादिषु अनेकेषु विषयेषु वैविध्यं दृश्यते एव। तथापि कश्मीरतः कन्याकुमारीपर्यन्तं जनाः गर्वेण स्वात्मानम् एकेनैव धर्मेण विजानन्ति, तदस्ति भारतीयत्वम्। अद्य यद्विषये वक्तव्यमस्ति तत् काव्यं, काव्यकर्तारश्च संस्कृतानुरागिषु अत्यन्तप्रियाः सन्ति। भाति मे भारतम् इत्यत्र सर्वाणि अपि पद्यानि अद्भुतानि एव सन्ति। तत्र द्वितीयमेवास्ति पद्यं। क्रुद्धहिंसा बले क्वास्त्यहिंसा जयः, कुत्र मुच्येत बद्धश्च मामन्तरा, प्रश्नमित्थं जगत् सम्मुखे स्थापयत्, भूतले भाति मे नारतं भारतम्। अस्यार्थः वर्तते क्रुद्ध हिंसात्मकस्य बलस्योपरि कुत्र अहिंसायाः जयः दृश्यते, ततश्च बद्धो जीवः मामन्तरा कुत्र मुक्तिमाप्नोति इति प्रश्नद्वयं जगत्सम्मुखे प्रस्थापयत् मम भारतं भूतले अनारतं भाति। यतो हि अहिंसा परमो धर्मः इति मन्यमानाः अस्माकं ऋषयः एव अहिंसा परमो धर्मः इति वक्तुम् उत तदाचरितुं प्रभवन्ति नान्ये। एवञ्च चतुर्विध पुरुषार्थेषु अन्यतमं मोक्षं प्राप्तुम् उत मोक्षोपयोगी वाक्योपदेशम् उपदेष्टुम् अस्माकं भारतीयाः ऋषयः एव समर्थाः सन्ति नान्ये इति मे मतिः। ततश्च भारतीयैकत्वं प्रतिपादयन् कविवरेण्याः अग्रे विलिखन्ति यद् वेशभूषाशनोपासना पद्धति क्रीडनामोदसंस्कारवृत्त्यादिषु यद्धि भिन्नं सदप्यस्त्यभिन्नं सदा, भूतले भाति तन्मामकं भारतम्। इस श्लोक का अर्थ में कुछ हिंदी पंक्तियां सुनाकर बताना चाहूंगा कि मंदिर में दाना चुगकर चिड़िया मस्जिद में पानी पीती है। मैंने सुना है राधा की चुनरी कोई सलमा बेगम सीती है। एक रफी था महफिल में, रघुपति राघव गाता था। प्रेमचंद जो बच्चों को ईदगाह सुनाता था। कभी कन्हैया की महिमा गाता रसखान सुनाई देता है। औरों को दिखते होंगे हिंदू और मुसलमान, मुझे तो हर शख्स में इंसान दिखाई देता है। तो एतदेवास्ति अस्माकं विशाल हृदयं भायुक्तं भारतम्। अस्तु, नमामि। देवाङ्गमहोदयाय धन्यवादाः। अग्रिमा वर्तते चारुलमहोदया। सा आगत्य व्याख्यातु इति प्रार्थये। Good morning to all of you presenting here.
Here Charles Jain presenting a speech on Bharati Mein Bharatam. Days before, I read the book, not only the book, but the praises of our nation, beauty of our nation. Not taking more time, I'm starting my speech. So first of all, I choose the 60th shlok, little bit of 90th shlok also. Because when I was choosing my topic, so it's very tough because all of these shlokas of our nation, of our beauty of nation, and obviously all of our us. So it's not possible to take all these shlokas as on my speech, but I took 60th and 98th shlok as today's speech. So shlok is यस्य यस्य दिल्ली स्थिते रक्ते दुर्गे शुभे संसदशोत्तमाङ्गे त्रिरङ्गध्यजः सार्वभौमामि स्व सत्यमां वतुल्लसन् भूतले भाति तन्मामकं भारतम्. Where on the Red Fort and Parliament House of Delhi, tricolor flag fluttering in the air proclaims its beauty that my Bharat glows on the earth. Just imagine that moment our Prime Minister Pandit Jawaharlal Nehru is standing on the Red Fort and announcing of our freedom, of our nation's freedom. Tricolor flag with Ashok Chakra was fluttering in the air, blowing in the air. The happiest moment to all of the Indians, to all those are presenting in front of the Red Fort, their happy faces. We are because we get freedom from Britishers. So we remember the struggle of our freedom fighters. Our India is just pure. That's why we called our India Bharat Mata. Now, I like this slok because in present we are sitting and discussing about our nation, sitting and enjoying with our families, all because of the freedom, the biggest achievement of all of us of this nation. Otherwise, now all we are dependent on the Britishers. The purity of our India has become invisible. The softness of all our Indians become the cruel. So all we are enjoying today, educating and living in peace, all because of our freedom. That's why I like this slok. Now the next shlok is 98th shlok. मामकी नागिरः शक्तिमत्योऽपिनो वर्णनं पूर्णतो यस्य कर्तुं क्षमः वर्णनातीत मे वानुभूयेत यद् भूतले भाति तन्मामकं भारतम्. My words, through powerful, cannot sing when perfect beauty, which is indescribable and is the subject of realization only. That's why Bharat glows on the earth. In this slok, poet is telling about obviously our nation, but he is telling my words through powerful cannot sing cannot sing the perfectness and the purity of our nation, which is indescribable and is the subject of realization only, that the Bharat glows on the earth. We can only feel the beauty, the talent, the powers of India because we are not capable to praise the India. It's the living of our it's the living, it's the feeling and what we are experiencing now. We can't describe it from our words, from our actions because our words are less than the powers and talents of nations. How much I am able to say, I said, but it's very less. I pray that our India will glow, move in coming days, and we should always be proud of our nation, of our Mother Earth. Jai Hind, Jai Bharat. Thank you. थैंक यू चारुल जी, चारुल महोदयाय धन्यवादाः. अग्रिमः वक्ता वर्तते मंथन भट्ट महोदयः. तम् आमन्त्रयामि स्वीयं प्रियपद्यं व्याख्यातुम् इति. नमो नमः सर्वेभ्यः. अहमस्मि मन्थनभट्टः. मम लघुपरिचयः इति अहमस्मि भारतीयः. अस्तु, अधुना इत्यस्मिन् पुस्तके 12तम श्लोकं वदाम्यहं. वैज्ञानिक च आध्यात्मिक द्वयोः क्षेत्रयोः कोर्डिनेशन् कृत्वा अग्रे अग्रे गच्छाम्यहं. विनोदमपि कृत्वा अग्रे वदिष्यामि. 12तमः श्लोकं वर्तते. विद्युदुत्पादने तैलसंशोधने इन्धनान्वेषणे लौहनिष्पादने
यंत्र निर्माण कार्ये च पूर्णक्षमं भूतले भाति मे नारतं भारत। अस्तु, अस्माभिः श्रूयते, उच्यते यत् एकः शब्दः सम्यक् ज्ञातः शास्त्रान्वितः सुप्रयुक्तः स्वर्गे लोके कामधुग् भवति इत्यस्मिन् 12तम श्लोके एकः पदं चित्वा अग्रे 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 वदिष्यामि। प्रथमतः विद्युत् उत्पादने, विद्युत् इत्युक्ते पूर्णानन्दैः महोदयैः श्रूयते यत् भादीप्तौ, भादीप्ति प्रकाश, अभी संपूर्ण विश्व में जो विद्युत है, तो ऐसा नहीं है कि उस समय 2000 साल पहले, 4000 साल पहले, या यथा नंदति नंदति नंदत्येव यदा कृष्णम गच्छति, कृष्णम वदति, कृष्णम क्रीडति, तो रात को वो अंधेरे में या तो सब जगह अंधेरा ही होता होगा, उस समय भी विद्युत होती ही होगी। और वैज्ञानिक और दोनों दृष्टिकोण से उसे देखा जा सकता है। आध्यात्मिक दृष्टिकोण से विद्युत उत्पादने हम तो एक ही नाम जानते हैं, अस्माभिः श्रूयते पुनः पुनः पाठ्यपुस्तके अपि जेम्स वाट् जेम्स वाट् जेम्स वाट् इति श्रूयते अस्माभिः। तर्हि बहवः ऋषयः सन्ति, तस्य किं कार्य, तस्य कः ग्रन्थः, तत्तु वयं न जानीमः, परन्तु ज्ञातुम् इच्छामि, वयं सर्वे ज्ञातुम् इच्छामः, तत्तु गौरवमेव। अग्रे अस्ति तैलसंशोधने। तैल इत्युक्ते वैज्ञानिकदृष्टिकोणेन यदा दृश्यते यत् तैल इत्युक्ते डीजल् पेट्रोल्, अस्माभिः ऑटोमोबाइल्स् चलन्ति एतस्मिन् अधिकरणे, तर्हि तैल उपनिषदि उच्यते यत् तिलेषु तैलं दुग्धेषु घृतं। तो हम कहते हैं दृष्टि यथा दृष्टि तथा सृष्टि, तो दृष्टिकोण भी दिखता है और आध्यात्मिक दृष्टिकोण भी दिखता है जो लेखन करता है उनका। तो मुझे तो ये दिखता है कि तैल संशोधन यानी उन ऋषियों के बारे में कहा है जिन्होंने कहा है कि यथा तिलेषु तैलम दुग्धेषु घृतम, तो वही समवाय संबंध से अस्मिन् विश्वे ईश्वर अस्ति सर्वत्र। तो ये आध्यात्मिक दृष्टिकोण भी दिखता है, और वो जो भौतिक रूप से, व्यावहारिक रूप से जो तेल हम यूज करते हैं वो भी दिखता है। तैल संशोधने, ईंधनान्वेषणे, लौह निष्पादने। लौह निष्पादन है वो भी लौकिक या तो वैज्ञानिक दृष्टिकोण से जो आयरन हम यूज करते हैं वो कह सकते हैं, या तो ऐसा कह सकते हैं कि अस्मिन् अधिकरणे अस्मिन् एतस्मिन् भारते लोह पुरुष इत्युक्ते सरदार वल्लभ भाई पटेल अभवत् इति तु लोह पुरुषः अस्ति इति अस्माकं भारतम्। ऐसे भी अग्रे तु यंत्र निर्माण कार्ये च पूर्णक्षमम्। यंत्र इत्युक्ते यन्त्रनवम् इत्यस्मिन् ग्रन्थे दण्डैश्चक्रैश्च दन्तैश्च सरणि भ्रमणादिभिः शक्तेः उत्पादनं किं वा चालनं यन्त्रम् उच्यते। अस्माभिः मया मेकानिकल इंजीनियरिंग इत्यस्मिन् क्षेत्रे पठनम् अभवत्। तर्हि इति यन्त्रनवं मध्ये यः श्लोकं दत्तं कदापि न श्रूयते पूर्वं, तर्हि इति तु गौरवं वर्तते यन्त्रनवम् इत्यस्मिन् श्लोके। अग्रे च पूर्णक्षमं, पूर्ण शब्द श्रुत्वा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते इति तु छन्दबद्धः अपि वर्तते। अग्रे भूतले भाति मे अनारतं भारतं। भा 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 इति बहुवारं भा इति आगच्छन्ति वा आगच्छति। उपनिषदि एकः श्लोकं वर्तते, तत्तु वदितुम् इच्छामि अधुना। न तत्र सूर्यो भाति न चन्द्रतारकं, नेमा विद्युतो भान्ति कुतोऽयमग्निः, तमेव भान्तमनुभाति सर्वं, तस्य भासा सर्वमिदं विभाति। अधुना इत्यस्मिन् श्लोके छन्दो भंग कृत्वा तस्य धार्ष्ट्यं कृत्वा तस्य भाषा न भारतस्य भाषा सर्वमिदं विभाति इत्यस्मिन् विश्वे भारतस्य भाषा सर्वमिदं विभाति इति तु धार्ष्ट्यं करोम्यहं। तर्हि इति भारतस्य भाषा एव सर्वमिदं विभाति इति अहं मन्ये इति मम मतम्। अन्यस्य किं मतं यदहं न जानामि, तर्हि इति तु अस्माकं भारतम्। अस्तु, नमो नमः सर्वेभ्यः। धन्यवादाः मन्थन महोदयाय। अग्रिमा वक्त्री वर्तते प्रियंका महोदया। सा आगत्य प्रियपद्यं व्याख्यातु इति प्रार्थये। नमो नमः। मम वाणी श्रूयते वा? भाति में भारतम, यह पुस्तक, इस पुस्तक में से हमें अपनी प्रिय पंक्ति बतानी है। वास्तव में पहले मैं अपना परिचय देती हूँ। मेरा नाम प्रियंका जैन है और मैं गुना मध्य प्रदेश में रहती हूँ। मैंने
उदयपुर से शास्त्री किया है और अभी जयपुर परिसर से आचार्य कर रही हूँ। और आज इस में मैं सम्मिलित हुई हूँ। पुस्तक हमने यहाँ ली है भाति में भारतम, कि इस पुस्तक की प्रिय पंक्ति, वैसे तो सभी ही सब बहुत ही अच्छे बहुत ही अच्छे श्लोक लिखे हैं। एक श्लोक जो मुझे पसंद आया, जैसे हम सभी लोग हैं जो भी इस मीटिंग में जुड़े हुए हैं, तो अलग-अलग प्रकार के लोग हैं। ना जीवा नाना कम्मा, कहते हैं कि जो जैसा कर्म करता है फिर अगले भाव में उसे वैसा ही फल मिलता है, वैसा शरीर, वैसी वाणी, वैसी आवाज़, सब कुछ वैसा मिलता है। तो हम सब अलग-अलग होते हुए भी हम सब एक हैं। अनेकता में भी एकता को दिखाने वाला यह शास्त्र है, ये ग्रंथ है। जैसे कि यदि कोई किसी कश्मीरी व्यक्ति या किसी कर्नाटक में जो रहता है, ऐसी अलग-अलग जगह रहने वाले व्यक्ति से भी मैं मिलती हूँ, तो कहीं न कहीं मेरा और उनका संबंध है, क्योंकि हम सब भारतीय हैं। मैंने एक श्लोक लिया है, जैसे देवांग भैया ने भी बोल चुके हैं उसके ऊपर थोड़ा बहुत। वही श्लोक, वही मेरा भी है, मैं आप सबको सुनाना चाहूँगी। भाति में भारतम, भाति में भारतम, भूतले भाति में नारतं भारतम। वेशभूषासनोपासना पद्धति क्रीडना मोद संस्कार व्रत्यादिषु यद्य भिन्नं सदप्यस्ति भिन्नं सदा, भूतले भाति तन्मामकं भारतं, भाति में भारतम, भाति में भारतम, भूतले भाति में नारतं भारतम। इस बहुत ही सरल है, आप सभी को इसका अर्थ ज्ञात हो गया होगा। वेशभूषा, हम सभी के वस्त्र अलग-अलग हैं, चूँकि कहीं पर सर्दी अधिक होती है, कहीं पर गर्मी अधिक होती है, तो सभी के वेशभूषा में परिवर्तन है। कोई कुर्ता पजामा पहनता है, कोई पैंट शर्ट पहनता है। भोजन में अंतर है, उपासना पद्धति में दर्शन, पूजन, पाठ, भगवान की भक्ति स्तुति करने में हम सब में अंतर है। खेल-कूद में अंतर है, कहीं गिल्ली-डंडा खेलते हैं, कहीं कुछ और खेलते होंगे। वैसे आमोद-प्रमोद के जो साधन हैं, उनमें भी अंतर है, संस्कारों में भी अंतर है, और आजीविका के जो साधन हैं, वह सब भी अलग-अलग हैं। फिर भी इन सब भिन्नता होने पर भी हम सब में अभिन्नता है, जो कि सदा विद्यमान रहती है। वह क्या है कि हम सभी भारतीय हैं। हो सकता है भारत देश में ही यदि हम विचरण करें, कहीं जाएँ, तो हमें ये सब अलग-अलग लगेंगे कि ये कहीं और के हैं, ये कहीं और के हैं। लेकिन यदि हम भारत से बाहर निकलते हैं, तो हमें किसी भी भारतीय से मिलने में बहुत प्रशंसा होती है। जैसे हम किसी अपने पड़ोसी से ही मिल रहे हों, यदि हमें पता चले हम कहीं बाहर हों, अमेरिका में हों, लंदन में हों, और हमें पता चले ये भारत से आया है, तो कहीं न कहीं हमें उससे लगाव हो जाता है। वैसे ही हम अपने देश में रहकर हम अलग-अलग हमारी अलग-अलग वेशभूषा है, भोजन पद्धति है, खान-पान है, रहन-सहन है, फिर भी हम सभी एक हैं, जो भिन्न-भिन्न होने पर भी एकता के सूत्र में बांधे, वह ऐसा भारत देश है। नमो नमः। धन्यवादः। प्रियंका महोदयायै धन्यवादाः। अग्रिमम् अहम् अंकितकुमारशर्मा महोदयम् आमन्त्रयामि यत् सः आगत्य प्रियं पद्यं व्याख्यातु इति। वन्दे संस्कृतमातरम्। अहम् अंकित कुमार शर्मा, इदानीं राजस्थान अंकित न श्रूयते। सर्वैः श्रूयते वा अंकितस्य ध्वनिः? स्वीय भक्त्या तथा तोषयन्ति प्रभुं, भूतले भाति तन्मामकं भारतम्। प्रप्रथमे तु एतस्य काव्यस्य मूला पंक्ति, प्रथमा पंक्ति अथवा मुख्या पंक्ति वर्तते, भूतले भाति मे नारतं भारतम्। अस्मिन् पद्ये इयं पंक्ति वर्तते, भूतले भाति तन्मामकं भारतम्।
अतः अस्मिन् पद्ये अथवा अस्मिन् चरणे कविः वर्णयति यत् अत्र भारतं यद् अस्ति तत् अनारतं तु अस्त्येव, परन्तु अत्र भारतं मामकं भारतम् इति अस्ति। अतः अस्मिन् पद्ये स अत्यधिकं स्वत्वम् आत्मभावं प्रकटयति। यथा किमर्थं प्रकटयति अत्र अस्ति यस्य गेहेषु सत्यस्त्रियः प्रत्यहम्। अस्माकं या वैदिकी संस्कृति वर्तते तस्यां यथा आचार्याः उपदिशन्ति अस्माकं समारोहे संस्कारे मातृदेवो भवः। सर्वप्रथमं वयं मातरं देवं मन्यामहे। अतः अस्मिन् पद्ये मातृशक्तेः एव वन्दना वर्तते। अत्र अस्ति यस्य गेषु सत्यः स्त्रियः प्रत्यहम्। सत्यः स्त्रियः, सती इति काचित् परंपरा वर्तते यत्र स्त्रियः आत्मानं अन्यतमम् उत्कृष्टतमं महोच्चं यद्भावं वर्तते तस्मिन् भावने स्वजीवनं जीवन्ति। यथा सती इत्यस्य अर्थः भवति अस्तीति सती, या भवति, यः भवति। अतः सत्यः स्त्रियः इत्युक्ते यासां स्त्रीणां जीवनम् अथवा यशः अथवा भावः सर्वदा सततं तिष्ठति। तादृश्यः सत्यः स्त्रियः यस्य गेहेषु नीराजनं कुर्वते प्रत्यहम्। अस्माकं संस्कृति पुनः आध्यात्मिकी संस्कृति वर्तते। आध्यात्मिकी संस्कृति वर्तते इत्युक्ते अस्माकं प्रतिदिनं जीवनस्य दिवसस्य आरम्भः समर्चनया भवति, ईशार्चनेन भवति। अत्र अस्ति तत्रापि यथा विवाह काले यदा विवाह संस्कारः भवति चेत् या महिला या कन्या वरयति वरं सा धर्मपत्नी इति पदम् अलङ्कुर्वन्ति। धर्मपत्नी इत्युक्ते तस्याः कारणेन सः नरः सः वरः धर्मं लभते। अतः अत्र अस्ति वर्णनं स्त्रियः नीराजनं कुर्वते। ये जनाः वदन्ति स्त्रीणां धर्मणि अधिकारः नास्ति तस्यापि निराकरणम् अस्मिन् पद्ये भवति। यतोहि कविवति एतन् न विरचितं नराः नीराजनं कुर्वन्ति धर्माचरणं कुर्वन्ति। अत्र स्त्रीणां वर्णनमस्ति। स्त्रियः धर्माचरणं नीराजनं कुर्वन्ति। कथं कुर्वन्ति? दीपम् उज्ज्वाल्य। अंतिमा पंक्तिया अस्ति सा अस्ति भूतले भाति। भाति इत्युक्ते प्रकाशमाना भवति। प्रकाशः इत्युक्ते भारतस्य प्रकाशः कः? तो भारतस्य प्रकाशः एषः एव। अस्माकं मातृशक्त्यां या अध्यात्म पद्धतिः वर्तते सः एव प्रकाशः। यतोहि मातृदेवो भव, माता एव प्रथमा गुरु, आद्या गुरुः। अतः माता यथा स्वसुतान् शिष्यान् पुत्रान् बोधयति तथैव तयैव रीत्या तेनैव ज्ञान भारतम् अग्रे विश्वे वर्धयन्ति तस्य पुत्राः। अतः मातृभिः लालितं, मातृभिः पोषितं, मातृभिः प्रदत्तं यद् ज्ञानं संततिषु वर्तते तेनेव ज्ञानेन भारतः स्वकीयं वैभवं भारतीयाः आत्मनः आध्यात्मिकं ज्ञानम् आत्मनः निष्ठां विश्वेपि प्रसारयन्ति। अतः स्त्रियः एव मूलभूताः भारतस्य वैभववर्धनाय। पुनः तृतीया पंक्ति वर्तते स्वीय भक्त्या तथा तोषयन्ति प्रभुं। कथं तोषयन्ति प्रभुं? स्वीय भक्त्या, अर्थात देवात् अपि महनीया भगवतः अपि अन्यतमाः पूजनीयाः स्वयं स्त्रियः एव।
यतोहि स्त्री एव राष्ट्रनिर्माणे मुख्या आद्या। अतः ताः स्त्रियः स्वीय भक्त्या आत्मनः भक्त्या न तु भगवतः भक्त्या आत्मनः भक्त्या तोषयन्ति प्रभुं। हरेः पूजा एव तत्र आद्या न वर्तते, मुख्या न वर्तते। ताः स्त्रियः स्वस्य सतीत्वं रक्षयित्वा स्वस्य भक्त्या माध्यमेन एव प्रभुं तोषयन्ति। पुनः अपि भवति, यतोहि किमस्ति अस्माकं शास्त्रेषु उद्धरेद आत्मना आत्मानम् इति गीतायाः वचनम्। अतः आत्मनः उद्धारः भवति। तथैव एताः योषितः आत्मनः भक्त्या स्वभक्त्या स्वीयभक्त्या प्रभुं तोषयन्ति। प्रभु अपि तासां स्वभक्त्या तुष्टः भवति। पुनः अपरम अर्थः एतदपि भवति, स्वीय भक्त्या अपनी भक्ति के माध्यम से हरिं तोषयन्ति, प्रभुं तोषयन्ति इति। एतादृशं भारतं कीदृशं भारतं? मामकं भारतम्। अनारतं तु अस्ति एव। अत्र कविः वर्णयति मामकं भारतम्। अत्र सः स्वकीयं नैजं प्रदर्शयति। यतोहि भारतमस्ति मम अस्ति। मम भारतं किमर्थं? यतोहि अत्र योषितः महिलाः स्त्रियः आत्मनः धर्मेण आत्मनः ज्ञानेन स्वीयभक्त्या च हरिं तोषयन्ति। सः हरिः भारतमेव, यस्य विभा भाति, यस्य प्रभा विश्वेपि भाति, सः प्रभु अपि भारतम् अस्ति। अतः एतत् पद्यं मदर्थे अत्यन्तमपि प्रियतमं पद्यं वर्तते। इतोपि पद्यानि सन्ति एव, परन्तु अहं मतमुपस्थाप्य सादरं चरणेषु नतमस्तके भूत्वा स्वविचारम् उपसंहरामि। वन्दे, नमो नमः, धन्यवादः। अंकितकुमार शर्मा महोदयाय धन्यवादाः। अग्रिमः वक्ता वर्तते सानुकुमारपति महोदयः। सः आगत्य स्वकीयं वक्तव्यं वदतु इति प्रार्थयामि। Hello. Hi. Am I audible? Yes, you are. Okay. So thank you for calling me over here. I am Sanu Kumarpati. I am doing my PhD from Rashtriya Sanskrit Samsthan, Puri campus. Honestly, I didn't go through the whole book, but whenever I saw one verse, I knew all the verses are equally good. So one can easily understand why Shuklaji was conferred Padma Shri, because all the slokas has been very good. So I chose two slokas here. One is Shampradam Shankaram Madhavam Raghavam Parvatim Radhikam Janakin Chastubat Vitthalam Buddhadevam Jinam Chasmarat Bhutale Bhatime Naratam Bharatam. So it clarifies that we worship many gods and gods, but here we all are same. We don't deserve to fight here, right? Because in every regions, in every religious aspect, we are different. We are not the same. But in India, we can find many religions. Here we can worship Shankara, we can worship Buddha, we can worship Jinendra, but we equally do the main things. I mean, what we worship is our main Tanu, you are on mute right now. Sanu, can you hear me? Sanu.
Please unmute. Yeah, now. Sorry. Am I audible now? Yes. Okay, sorry. So many people, what they do, they just misinterpret. But we don't deserve to do all these things, because in India, the preamble in the Constitution preamble says, आवाज नहीं। sorry, I can't find anything here. किं जातम्? सानु म्यूट् इति वीडियो अपि पॉस् इति दर्शयति। यावत् तस्य समस्यायाः फलादिकं न मिलति तावत् अन्यः कश्चित् आहूतव्यः। एवं सानु महोदयाय धन्यवादाः। पुनः सा समस्या यदि निवारिता तर्हि पुनः तम् आह्वयामि। अधुना विपाशा महोदयां प्रार्थयेत् सा आगत्य स्वकीयं वक्तव्यं वदेदिति। सर्वेभ्यो नमो नमः। अद्य वयं भाति मे भारतम् इति पुस्तकस्य उपरि चर्चां कुर्मः। पुस्तकं तु पूर्वं मया पूर्णं न पठितम् आसीत् एतस्य परिचर्चायाः पूर्वं, परन्तु तस्य पुस्तकस्य श्लोकाः तु मया श्रुताः एव सन्ति। यतः पंडित रमाकान्त शुक्ल महोदयस्य साक्षात् दर्शनमपि मम जातं यदा वयं कौमुदी महोत्सवे स्मः देहल्यां, तदा तस्य मुखेन एव काञ्चन श्लोकान् अहं श्रुतवती। अतः ते श्लोकास्तु प्रियाः आसन् एव, अपि च एतस्य पुस्तकस्य पठनस्य अपि इच्छा ततः एव आसीत्। परन्तु अद्य अवसरः प्राप्तः सम्पूर्णस्य पुस्तकस्य पठनस्य। तत्र अहम् एकं श्लोकं वक्तुम् इच्छामि। नवमः श्लोकः अस्ति। तत्र भारतस्य ये नद्यः सन्ति तासाम् उल्लेखः वर्तते। जाह्नवी चन्द्रभागा जलैः पावितं, भानुजा नर्मदा वीचिभिर्लालितं, तुंगभद्रा विपाशादिभिर्भावितं, भूतले भाति मे नारतं भारतम्। अयं श्लोकः प्रियः वर्तते यतः अस्मिन् मम नामोल्लेखः अपि अस्ति। अतः यदा नवम्यां कक्षायाम् आसम् अहं, तदा अस्माकं पाठः आसीत् भारते नास्ति मे जीवनं जीवनं, यस्मिन् एतस्य एव पुस्तकस्य केचन श्लोकाः आसन्। केन्द्रीय विद्यालये तत्र CBSE बोर्ड मध्ये आसीत् पाठः। तत्रापि अयं श्लोकः आसीत् तदा। अतः बहु रोचते यत् ओ मम नाम अपि पुस्तके अस्ति इति कृत्वा। पुनश्च कोरोना कालमध्ये मया एकमेव कार्यं कृतम् आसीत्, यत् सूचीकर्मणा इत्युक्ते एम्ब्रायडरीतः मम करवस्त्रे भारतस्य निर्माणं कृतम् आसीत्। तस्मिन्नपि मया तत् सा पंक्ति लिखिता वर्तते। अहं दर्शयितुम् इच्छामि केवलं यत् इति अस्ति। भवान् द्रष्टुं शक्नोति प्रायः भवन्तः सर्वे यत् तुंगभद्रा विपाशादिभिर्भावितं, भूतले भाति मे नारतं। एषा पंक्ति मया रोचते। पुनश्च एकं श्लोकम् इतोपि उद्धर्तुम् इच्छामि। सः श्लोकः पुस्तके नास्ति, अपि तु तत्र समर्पणे अस्ति यत् एतत् पुस्तकम् अहं कस्मै समर्पयामि। लेखकेन तत्र उक्तम् अस्ति, भारते वर्तते मे परं सम्बलं, भारतं नित्यमेव स्मरामि प्रियं, भारते नास्ति मे जीवनं जीवनं,
भारतायर्पितं मेऽखिलं चेष्टितं, कि भारताय मे अखिलं चेष्टितम् अर्पितं वर्तते। अयं श्लोकः अपि प्रियः वर्तते, यतः एतेन श्लोकेन सह अपि एका घटना वर्तते, यत् अस्माकं यः पाठः आसीत् नवम्यां कक्षायां, तस्य पाठस्य नाम आसीत् भारते नास्ति मे जीवनं जीवनम्। यदा मम शिक्षिका नीता मैम सा पाठितवती, सा पृष्टवती यत् अत्र लिखितमस्ति भारते नास्ति मे जीवनं जीवनं, यत् भारत में मेरा जीवन जीवन ही नहीं है। कीदृशः कवि अयं यत् भारतस्य निन्दां करोति, यत् भारते नास्ति मे जीवनं जीवनं। वयं सर्वे अपि चिन्तितवन्तः, आं महोदय सत्यं वर्तते, कथं भविष्यति। पुनश्च मया दृष्टं यत् भारते नास्ति इति पदम् एकमेव, तदा मैं अत्र भारतेन अस्ति मे जीवनं जीवनम् इति वर्तते, न तु भारते नास्ति इति नास्ति। तदा महोदय बहु प्रसन्ना जाता, यत् वेरी गुड इति एव अहम् इच्छामि स्म, यत् कोऽपि इति सन्धिः वर्तते इति अपि तत्र भवान् पश्यतु। आम् इत्येवं लिखितम् अस्ति। अपि च पुस्तकं बहु सुन्दरम् अस्ति, सर्वैः पाठ्यम् अस्ति। इतोपि अहम् एकं वक्तुम् इच्छामि यत् PDF मध्ये प्रायः सर्वैः पठितम् अस्ति पुस्तकं, परन्तु यदा कदापि अवसरः लभेत्, कुत्रचित् अपि प्राप्येत्, कृपया पुस्तकं क्रीणातु, येन तत् सर्वं लेखकस्य अपि लाभाय पुनश्च संस्कृतस्य अपि प्रसाराय भवेत्। अतः यदा कदापि भवितुमर्हति तर्हि करोतु इति। धन्यवादः। पिपाशा महोदयायै धन्यवादाः। अन्ते अहमपि किञ्चित् वक्तुमीहे यत् सर्वाणि पद्यान्येव अत्र अस्मिन् पुस्तके रमणीयानि सन्ति। सर्वेषामपि कं पद्यं चिनुमः इति भ्रमस्तु भवेदेव, यतोहि अरमणीयं पद्यं तु अत्र नास्ति एव, सर्वाणि पद्यान्यपि रमणीयानि सन्ति। एवम् अहं यदा इदं पुस्तकं पठितवान् तदा किं कृतवान्, किं पद्यं चेतव्यम् इति चिन्तया यत् पद्यं मह्यम् अरोचत तत् पद्यं स्क्रीन्शाट् स्वीकृतवान्। एवं स्क्रीन्शाट् स्वीकृत्य अन्ते यदा पुस्तकं समापितवान् तदा नाम 33 स्क्रीन्शाट्स् आसन्। तर्हि सर्वाणि पद्यान्यपि रमणीयानि सन्ति एव, सर्वेषामपि भ्रमः भवेदेव यत् कं पद्यं चिनोमि इति। तादृशः भ्रमः ममापि अजायत इति उक्त्वा ग्रन्थस्य 37तमः श्लोकः वर्तते। यत्र वृन्दावने गोधनं चारयन् स्वीयमन्दस्मितैः पापमुन्मूलयन् चारुकादम्बिनी नीलगोपालको भूतले भाति तन्मामकं भारतम् इति 37तमं पद्यं। तद् मम प्रियतमं पद्यं वर्तते अस्मात् पुस्तकात्। अत्र वैशिष्ट्यं किं वर्तते इत्युक्ते पूर्णानन्दमहोदयेन पूर्वं तद्वैशिष्ट्यं मयापि वक्तव्यमासीत्, वक्तव्यमिति अहं चिन्तितवान्, तेनापि उक्तं यत् चारयन् इति अत्र वर्तमानकालः प्रयुक्तः वर्तते कविना। तर्हि कृष्णः कदाचित् तत्र आसीत् इति नास्ति, कदाचित् बभूव इति नास्ति, अद्यापि कृष्णः तत्र अस्ति। पुनः भारतीयैः अपि एवमेव कल्प्यते यत् अद्यापि वृन्दावने कृष्णः निवसति, अद्यापि भारतीयानाम् उपरि कृष्णस्य कृपा वर्तते इत्येव कल्प्यते। तदेकं वैशिष्ट्यमस्ति। पुनः अत्र क्रियापदं कुत्र इति प्रश्नः भवति, नाम चारयन् पापमुन्मूलयन् इत्यादिकम् उक्तं। तर्हि भाति इति यत् क्रियापदं वर्तते तदेव चारुकादम्बिनी नीलगोपालको यत्र वृन्दावने भाति तत् मामकं भारतं भूतले भाति इति भाति इत्यस्य क्रियापदस्य उभयत्र अन्वयः कर्तव्यः भवति। पुनः स्वीयमन्दस्मितैः पापम् उन्मूलयन् इति कविना अत्र उक्तम्। उन्मूलनं नाम समूलं विनाशनम् इति अर्थः वर्तते, कटिंग फ्रॉम द रूट और डिस्ट्रॉइंग फ्रॉम द रूट। तर्हि स्वकीयेन मन्दस्मितेनैव पापम् उन्मूलयितुं समर्थः
भवति श्रीकृष्ण भगवान्। तस्य यथा महिमा अस्ति तथैव अत्र कविना वर्णितं वर्तते, स्वीयमन्दस्मितैः पापम् उन्मूलयन् इति। तदपि मह्यं बहु अरोचत अस्मिन् पद्ये। पुनः चारु कादम्बिनी नीलगोपालकः, नाम कादम्बिनी इत्युक्ते मेघमाला भवति, कादम्बिनी मेघमाला इत्यमरकोशे अस्ति। चारु चारु नाम सुन्दरं, सुन्दरकादम्बिनी, तदिव यः गोपालः नीलवर्णः अस्ति तादृशः कृष्णः भूतले भाति इति अस्य अर्थः वर्तते। तस्मात् इदं पद्यं मह्यं बहु अरोचत इति। पुनः सर्वाण्यपि पद्यानि तत्र अस्मिन् पुस्तके अरोचन्त, सर्वाणि अपि रमणीयानि पद्यानि सन्ति। एवं यानि यानि पद्यानि त्यक्तानि तानि अपि रमणीयानि सन्ति, किन्तु समयाभावात् सर्वाणि पद्यान्यपि अत्र व्याख्यातुं न शक्तानि। प्रेक्षकाणां कृते एका प्रार्थना वर्तते यत् ते अपि इदं पुस्तकं क्रीत्वा पठन्तु, पठित्वा सम्यक्तया भारतस्य महिमाम् अवगच्छन्तु इति प्रेक्षकाणां कृते प्रार्थना वर्तते। पुनः ये वक्तारः सन्ति तेषां सर्वेषां कृते चवैतु हि इत्यस्य पक्षतः कृतज्ञतां समर्पयामि। पुनः वक्तृषु वा यदि कश्चित् किमपि वक्तुम् इच्छति चेत् निमेषद्वयं दीयते तेषां कृते। कोऽपि वक्तुम् इच्छति वा, किमपि कामपि विशिष्टां सूचनां दातुम् इच्छति वा? पुस्तकस्य या धारा वर्तते PDF नाम, तर्हि सा तत्र YouTube माध्यमेन यदि दातुं शक्यते चेत् तर्हि दीयताम्। एवम् एवम् अवश्यं तत्र डिस्क्रिप्शन मध्ये स्थापयिष्यामः, योजयामः। अतः सहजतया प्राप्स्यते पुस्तकम्। एवम् एवं सर्वेभ्यः धन्यवादाः इति कृष्णकान्तमहोदयेन अपि उक्तम्। अस्तु, प्रेक्षकाणां कृते एषा एव प्रार्थना आसीत् यत् सर्वैः इदं पुस्तकं पठ्यतामिति। अवश्यमेव कार्यक्रममपि पश्यन्तु, पुनः पुस्तकमपि पठन्तु इति। पुनः पुस्तकस्य रचयित्रीन् प्रति कृतज्ञतां समर्पयितुम् इच्छामि, पद्मश्री रमाकान्तशुक्लमहोदयान् प्रति। चवैतु हि पुनश्च सर्वेषां संस्कृतज्ञानां पक्षतः तेषां कृते धन्यवादाः। एवं ये च अनन्तरं पुस्तकं पठिष्यन्ति तेपि कमेण्ट् माध्यमेन विचारधारां प्रस्तौतुं शक्नुवन्ति यत् कीदृशी पुस्तकं कीदृशम् आसीत् इति। पुनः अन्ते एका च सूचना अथवा प्रार्थना वर्तते यत् चवैतु हि इत्यस्य फेस्बुक पुटम् अथवा यूट्यूब चैनल यद् वर्तते तत् सब्स्क्राइब कुर्वन्तु, फेस्बुक पुटं लाइक कुर्वन्तु। पुनः स्वमित्राणि अपि लाइक अथवा सब्स्क्राइब कर्तुम् आमन्त्रयन्तु इति। एवं शान्तिपाठेन कार्यक्रमं समापयामः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। नमो नमः। सर्वेभ्यः धन्यवादाः।